वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतं व्याहरामि। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायकाचार्य रूपेण कार्यं करोमि। अद्य भवतां कृते परम लघु मंजूषायां नामार्थ निर्णये प्रथमः पाठः भवति। तत्र पंचकं प्रातिपदिकार्थः, नामार्थो नाम प्रातिपदिकार्थः। तत्र अयं प्रथमः पाठः। अस्मिन् पाठे ये मुख्याः विषयाः सन्ति प्रतिपादनीयाः ते इत्थं सन्ति। जातिः नामार्थः इति पक्षोपस्थापनं, जातिः नामार्थः इति पक्षे प्रमाणं, व्यक्तिः नामार्थः इति पक्षस्य उपस्थापनं, व्यक्तिः नामार्थः इति पक्षे प्रमाणोपन्यासः इति एते मुख्याः विषयाः अत्र सन्ति इति। अधुना नामार्थ प्रकरणस्य आरम्भः कारकप्रकरणानन्तरं कृतमिति संगतिरपि काचित् द्रष्टव्या वर्तते। तद्विषये आलोचयामः। यथा इतः पूर्वं भवद्भिः कारकप्रकरणम् अधीतम्। तत्र एकैकस्य कारकस्य कोऽर्थः इति सम्यक् ज्ञातं च। तत्र कारकप्रकरणे सुविभक्तीनामर्थम् उक्त्वा ततः ग्रन्थकारः ग्रन्थे नामार्थप्रकरणम् आरभते। यतः सुविभक्तेः प्रकृतिभूतं भवति नाम, नाम इत्युक्ते प्रातिपदिकम्। यतः विभक्तयो हि प्रातिपदिकात् विधीयन्ते। तत्र पाणिनिमहर्षिणा ज्ञाप्रातिपदिकादिति प्रातिपदिकाधिकारम् आरभ्य विभक्तयः उक्ताः। इत्थञ्च तत्तद्विभक्तीनां प्रकृतभूतानि यानि नामानि तेषां कोऽर्थः इति जिज्ञासा जायते। अतएव ग्रन्थकारः कारकनिरूपणानन्तरं नामार्थप्रकरणम् आरब्धवान् इति पूर्वस्य अस्य च प्रकरणस्य संगतिः भवति। वस्तुतः नामानि नाम प्रातिपदिकानि अनन्तसंख्याकानि सन्ति। प्रत्येकं नाम्नश्च सह सह अर्थः भवत्येव। यथा रामः इत्युक्तौ दशरथस्य अपत्यं वा लोके विद्यमानः कश्चन मांसपिण्डः यस्य राम इति संज्ञा भवति, तमर्थं मनसीकृत्य अस्माभिः रामः इति शब्दः प्रयुज्यते। एवं सति यदा प्रत्येकं नाम्नः अर्थः लोके सिद्ध एव वर्तते, तर्हि का वा आवश्यकता पृथक्तया प्रकरणारम्भस्य यत्र नामार्थः विचार्यते इति चेत् उच्यते प्रत्येकमपि नाम्नः उच्चारणानन्तरं केषाञ्चन अर्थानां भानं स्वतः जायते। यथा रामः इति उच्चारिते स्वार्थः तत्र भासते, एवमेव लिङ्गादिप्रतीतिरपि तत्र भवति। यथा अत्र रामः इत्युक्ते रामत्वं, तदाश्रयः द्रव्यं नाम मांसपिण्डः यस्य संज्ञा विहिता, ततः लिङ्गं पुंस्त्वम् इति, ततः संख्या एकत्वादि संख्या, तदुत्तरं प्रथमायाः सत्वात् कर्तृत्वादिकारकं क्रमेण तत्र उपस्थितं भवति। इयञ्च प्रतीतिः सर्वेषु नामसु अनुगततया औत्सर्गिकतया च भवत्येव। अतः प्रकरणे अस्मिन् अस्माभिः एतेषामेव अर्थनिर्णयाय यत्नो विधीयते ग्रन्थोक्तदिशा। एवञ्च पंचकं मिलित्वैव पंचकं प्रातिपदिकार्थः इति सिद्धान्तश्च प्रसिद्धिम् आयातः। अस्माकं व्याकरणशास्त्रे पंचकं प्रातिपदिकार्थः इति प्रसिद्धश्च वर्तते अयं वादः। तत्र वादः किं सिद्धान्तः इति वक्तव्यं। तत्र पंचसु अर्थेषु स्वार्थरूप प्रवृत्तिनिमित्तम् एकमेव नामार्थ इति प्रथमः पक्षः। प्रवृत्तिनिमित्तं नार्थः अपितु द्रव्यं नामार्थः भवति इति द्वितीयः पक्षः। न केवलं प्रवृत्तिनिमित्तद्रव्ये अपितु स्वार्थद्रव्यलिङ्गानि एतत् त्रितयमपि नामार्थः इति तृतीयः पक्षः।
एवमेव एतत् त्रितय सहित वचनमपि नाम संख्या नामार्थः इति चतुर्थः पक्षः, एतत् चतुष्टय सहितं कारकं पंचकं प्रातिपदिकार्थः इति पंचमः पक्षः भवति। एवमेव लोकानुभव सिद्धमेतद् यत् शब्दोपि शाब्दबोधे भासते एव, तस्मात् न केवलं पंचकं प्रातिपदिकार्थः अपितु शब्देन सहितं षट्कं प्रातिपदिकार्थः इति अंगीकर्तव्यम् इत्यपि कश्चन पक्षः अत्र विचार्यते अन्ते। एवञ्च अस्मिन् पाठे मुख्यांशः वस्तुतः वर्तते अस्माकं यथा पूर्वमेव आदावेव मया सूचितं, जातिः नामार्थः उत व्यक्तिः नामार्थः इति पक्षद्वयं, तत्र पक्षद्वयस्य उपस्थापनं क्रियते, पक्षद्वये प्रमाणञ्च प्रस्तूयते। तत्र प्रथमः अयं पक्षः जातिः नामार्थः इति तस्य उपस्थापनम् इत्थं भवति ग्रन्थरीत्या। मीमांसकानां वस्तुतः अयं वादः, तत्र वाचकत्वशक्तिः जातौ वर्तते उत व्यक्तौ इति प्राचीनः विवादः प्रचलति शास्त्रे। तत्र जातिर्हि पदार्थस्य असाधारणः धर्मः, व्यक्तिस्तु द्रव्यविशेषः इति कथ्यते। तत्र मीमांसकाः जातौ शक्तिम् अंगीकुर्वन्ति, नैयायिकास्तु जातिविशिष्टे व्यक्तौ। अतः पंचकं प्रातिपदिकार्थ इत्यत्र स्वार्थशब्देन किं जातिः स्वीकार्या उत व्यक्तिः इति प्रश्ने मीमांसकाः शब्दानां जातौ शक्तिः लाघवात् व्यक्तीनाम् आनन्त्येन गौरवात् इति कथयन्ति। अत्रेदं ज्ञातव्यम्, अत्र जातिशब्देन न नित्यमेकमनेकानुगतं सामान्यमिति पारिभाषिक जातिशब्दः यः वर्तते सः न गृह्यते वस्तुतः, अपितु प्रवृत्तिनिमित्तम् अत्र विवक्षितं जातिशब्देन। तेन आकाशत्व अभावत्वादीनां जातित्वाभावेपि न काचित् क्षतिः। स्वार्थशब्देनापि तत्र आकाशत्वादीनां तु व्यक्तेरभेदस्तुल्यत्वम् इत्यादि रीत्या जातित्वं न संभवति एकत्वाद्, एतत् सर्वं तत्र मुक्तावल्याम् उक्तमस्ति। नैयायिकैः विस्तरेण तत्र विचारः वर्तते। अस्माकं प्रकृतस्य एतावदेव, नाम जातिशब्देन प्रवृत्तिनिमित्तं विवक्षितमिति। एवम् अत्र स्वार्थशब्देन तदेव विवक्षितमस्ति इति मीमांसकाः कथयन्ति। तस्मात् जातिः नामार्थः इति व्यवहारः जातिप्रवृत्तिनिमित्तकशब्दानाम् अभिप्रायेणैव वर्तते। सर्वत्र शब्दस्य जातिरेव अर्थः इत्यपि वक्तुं न शक्यते। अयमेव पक्षः जातिशक्तिवादः इति नाम्नापि प्रसिद्धः। अस्य अयम् आशयः। कोऽयं जातिशक्तिवादो नाम शब्दानां जातौ शक्तिः लाघवात्। कुतः? जातेः एकत्वेन सर्वत्र व्यक्तिषु अनुगततया उपलम्भात्। शक्तिग्रहोऽपि एकविषयत्वेन भवति इत्यतः जातौ शक्त्यङ्गीकारे लाघवं भवति। तत्र व्यवहार एव प्रमाणं वस्तुतः। यथा गोत्वं सर्वासु अपि गोव्यक्तिषु वर्तते, अतः अयङ्गौः अयङ्गौ अथवा इयङ्गौः इयङ्गौः इति एवम् उक्त्वा प्रत्येकं शक्तिग्रह आनन्त्यात् तत्र लाघवात् एकविषयत्वेन जातौ शक्तिः अङ्गीक्रियते चेत् लाघवं भवति इति मीमांसकानाम् आशयः। तत्र अयं प्रश्नः उदेति, शक्तिग्राहक शिरोमणिना व्यवहारेण व्यक्तावेव शब्दानां शक्तिग्रहात् कथं जातौ शक्ति सिद्ध्येत् इति चेत् कुतः इत्युक्ते शक्तिग्राहक शिरोमणि व्यवहारः भवति, तत्र व्यक्तवेव खलु सर्वोपि व्यवहारः क्रियते। तस्मात् शक्तिग्रहः तस्मिन्नेव भवति चेत् जातौ शक्तिः इति कथं भवद्भिः उच्यते इत्युक्ते अत्र समाधानं, व्यक्तीनाम् आनन्त्यात् तत्र शक्तिकल्पने गौरवं भवति। तद्धि भूतभविष्यद्वर्तमानानां गोव्यक्तीनाम् आनन्त्यात् एकदा उपस्थितेः असम्भवात् तावतिषु शक्तिग्रहासम्भवात् तदाश्रय भेदेन नानाशक्तिकल्पने गौरवं स्फुटम्। अत्र जाति पक्ष साधक युक्तयः इमः सन्ति। जातावेव शक्तिः
न तु व्यक्तौ इति स्वीकारे अस्ति किंचित् कारणम्। तथा ही नागृहीत विशेषणा बुद्धिः विशेष्ये उपजायते, विशेष्य नाम विशिष्टेषु उपजायते इति कश्चन न्यायः वर्तते। अस्य न्यायस्य अर्थः अगृहीतं विशेषणं यया बुद्ध्या सा अगृहीत विशेषणा बुद्धिः, नाम या बुद्धिः विशेषणं न विषयीकरोति सा बुद्धिः विशेष्ये नाम विशिष्टेषु नोपजायते इति न्यायस्य समुदितस्य अर्थः सा बुद्धि विशेषण विशिष्टं न विषयीकरोति यतो हि विशिष्ट बुद्धिं प्रति विशेषण ज्ञानस्य कारणत्वं वर्तते लोके। लोकसिद्धोऽयं विषयः। यथा न हि दण्डम् अविषयीकृत्य दण्ड विशिष्टं दण्डिनं या कापि बुद्धि विषयीकरोति। यतः दण्डी इत्युक्ते यथा तत्र ज्ञाने बुद्धिः दण्ड विशिष्टं विषयीकरोति तथैव दण्डमपि। दण्डम् अविषयीकृत्य कथमपि तद्विशिष्टस्य भानं न संभवति। एवञ्च शब्दादपि विशिष्टस्य यदि प्रतीतिः अनुभवसिद्धा तर्हि प्रथमतः विशेषणस्य प्रतीतिः शब्दात् संपादनीया। एवञ्च विशेषणे शक्तिकल्पनं विना विशिष्टस्य प्रतीतिरपि न संभवति। यदि विशेषण प्रतीत्युपपत्तये विशेषणे जातौ नाम प्रवृत्ति निमित्ते शक्तिः कल्प्यते तदानीं विशेष्ये नाम व्यक्तौ शक्तिकल्पनं नैव संभवति। कुतः इत्युक्तौ विशेष्यं नाभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इति न्यायेन। अभिधा नाम शब्दस्य शक्तिः, विशेष्यं नाम व्यक्तिं न गच्छेत् न बोधयति न विषयीकरोति इत्यर्थः। यतो हि सा अभिधा क्षीणशक्तिर्विशेषणे विशेषणांशं बोधयित्वा क्षीणा जाता इत्यस्मात्। एवञ्च विशिष्टबुद्धिं प्रति विशेषणज्ञानस्य कारणत्वात् प्रथमतः विशेषणे प्रवृत्तिनिमित्ते अवश्यं शब्देन बोधनीये। पुनः व्यक्तौ शक्तिः कल्पयितुं न शक्यते इति केवलं जातावेव शक्ति सिद्ध्यति इति मीमांसकानां पक्षः। अत्र कश्चन प्रश्नः, यदि भवन्मते केवलं जातावेव शक्तिस्तर्हि व्यक्ति प्रतीतिः कथं भवति? यतो हि गामानय इत्युक्ते आनयनादि क्रियासु सकलगोत्वजातेः आनयन असंभवात्। यदा गोव्यक्तिरेव आनीयते तदा व्यक्तेः अन्वयः कथं वक्तव्यः भवत्पक्षे इति प्रश्ने उत्तरमेवं सत्यम्। आनयनादि क्रियासु सकल गोत्वजातेः आनयन असंभवात् गोव्यक्तिरेव आनीयते, परन्तु तत्र व्यक्तेः अन्वयस्तु लक्षणया प्रतीतायाः भवति सर्वत्र। तेन कश्चित् दोषः नास्ति। यथोक्तं भवतैव आनयनादि क्रियासु सकल गोत्वजातेः आनयन असंभवात् जातेः लक्षणया व्यक्तेरुपस्थितिः भवति। तेन गवादि व्यक्तेः आनयनादि क्रियासु अन्वयः सुलभः, कोऽपि दोषः नास्ति। लक्षणा नाम स्वशक्य संबंधः इति सर्वैः अंगीक्रियते। तत्र स्वशक्य संबंधो लक्षणा इति इत्यत्र स्वं नाम जातिः तच्छक्यत्वं जातौ वर्तते, तत्संबंधः नाम सर्वासु व्यक्तिषु स्वाश्रयत्वम् इति संबंधः। स्वं नाम जातिः तदाश्रयत्वं निखिलासु व्यक्तिषु वर्तते इति लक्षणया आनयनादि क्रियासु व्यक्तेः अन्वयः सूपपादः इति अस्माकम् आशयः। अत्र पुनः पूर्वपक्षी कंठं गृह्णाति जातिशक्तिवादिनः। एवं तर्हि यदा लक्षणया जातौ शक्ति अंगीक्रियते तर्हि साक्षादेव एकस्यामेव व्यक्तौ शक्तिः कल्प्यताम्, तेन लक्षणाकृत गौरवं न भवति खलु इति चेत् सिद्धान्तिना उच्यते, यदि भवदुक्तरीत्या नाम व्यक्तिपक्षीवादिना त्वदुक्तरीत्या एकस्यां व्यक्तौ शक्तिः कल्प्यते इति मन्यतां, तदा एकस्यां व्यक्तौ शक्तिकल्पने शक्त्य विषयस्य व्यक्त्यन्तरस्य बोधो न स्यात् इति दोषः भवत्पक्षे वर्तते। अतः जातौ शक्तिः कल्पनीया इत्येव उचितं भवति। यतो हि एकस्यां व्यक्तौ तु शक्तिः गृहीता,
शक्तिग्रहः जातः, अपरस्यां व्यक्तौ किं कुर्मः, तस्मात् अयं दोषः भवत्पक्षे तिष्ठति, अस्माकं तु तथा अनुगतजातेः शक्तिकल्पनं क्रियते न दोषः। पुनः पूर्वपक्षे अत्र प्रतिबन्ध्या समादत्ते, भोः यथा भवता जातिशक्तिवादिना व्यक्तावन्वय संपादनाय लक्षणा स्वीक्रियते तद्वत् अस्माभिरपि व्यक्त्यन्तरस्य बोधविषयत्व संपादनाय व्यक्त्यन्तरे लक्षणा कल्प्यते, तेन को दोषः नास्ति। लक्षणाकल्पनं भवतः मम च समानं वर्तते, परन्तु मम मते व्यक्तेः साक्षादन्वयो भवति इति सौकर्यमस्ति, भवत्पक्षे साक्षात् न भवति इति। तस्मात् ममैव व्यक्तिशक्तिवादिनः एव मतं सम्यक् इति पूर्वपक्षी प्रतिबन्ध्य समाहितवान्। एवमुक्ते पूर्वपक्षिणं प्रति पुनः आक्षेपः क्रियते। व्यक्तिशक्तिवादिनः भवन्मते तु लक्षणायां स्वं नाम शब्दः स्वशक्यः व्यक्तिः तत्सम्बन्धः व्यक्त्यन्तरे कथं स्यात्। अस्मन्मते व्यक्त्यन्तरबोधः स्वसमवेताश्रयत्व संबंधेन भवति इति पूर्वपक्षिणा अत्र समाधानं दीयते। प्रश्नस्य आशयः भवद्भिः अवगतं स्यात्। व्यक्तिशक्तिवादिनः मते लक्षणायां स्वं नाम शब्दः स्वशक्यः व्यक्तिः तत्संबन्धः व्यक्त्यन्तरे कथम् उपपादनीयः। तस्मात् सः व्यक्तिशक्तिवादी पूर्वपक्षी कथयति, अस्मन्मते व्यक्त्यन्तरबोधः स्वसमवेताश्रयत्व संबंधेन भवति, तथा ही स्वं नाम शब्दः स्वशक्यः व्यक्तिः तत्संबन्धः व्यक्त्यन्तरे स्वसमवेताश्रयत्व संबंधेन भवति। स्वं अत्र व्यक्तिः भवति, तत्समवेता नाम तस्मिन् समवायेन वर्तमाना जातिः तदाश्रयत्वं व्यक्त्यन्तरे वर्तते इति रीत्या स्वशक्य संबंधः स्वसमवेताश्रयत्व संबंधः भवति। तस्मात् अस्माकमपि तत्र व्यक्त्यन्तरे शक्तिबोधः भविष्यति। तदानीं सिद्धान्ति पुनः प्रत्यवतिष्ठते, अंततो गत्वा व्यक्तिशक्तिवादिना भवता व्यक्त्यन्तरस्य बोधविषयत्व संपादनाय व्यक्त्यन्तरे लक्षणा कल्पनीया खलु, कल्पनीयैव भवति, परन्तु भवन्मते मम मते च अस्ति वैलक्षण्यं किञ्चित्। अस्माकं जातिशक्तिवादिनां मते जातिरेव शब्दस्य शक्यः अर्थः इति स्वीकारे व्यक्तिप्रतीतिः लक्षणया उपवादनीया भवति, यद्यपि तथापि लक्षणाघटक संबंधे तत्र अस्ति लाघवम्। यथा अस्मन्मते स्वं नाम जातिः, तच्छक्यत्वं जातौ, तत्संबंधो नाम सर्वासु व्यक्तिषु स्वाश्रयत्वमेव वर्तते। स्वाश्रयत्वं नाम स्वं जातिः तदाश्रयत्वं निखिलासु व्यक्तिषु इति लक्षणाघटक संबंधे लाघवं वर्तते। व्यक्तिशक्तिवादिनः भवन्मते तु स्वं नाम शब्दः स्वशक्यः व्यक्तिः तत्संबंधः व्यक्त्यन्तरे कथमिति चेत् स्वसमवेताश्रयत्वं संबंधः इति गुरुभूतः संबंधः भवता आश्रीयते। स्वं व्यक्तिः भवति, तत्समवेता नाम तस्मिन् समवायेन वर्तमाना जातिः, नेक्स्ट तदाश्रयत्वं व्यक्त्यन्तरे वर्तते इति रीत्या स्वशक्य संबंधः कल्पनीयः भवति भवता गुरुतरः। तत्र भवतः लक्षणायां स्वसमवेताश्रयत्व संबंधत्वं वर्तते, अस्माकं तु स्वाश्रयत्वमेव इति लक्षणाघटक संबंधे लाघवम् अस्ति। इदमेव अत्र भवतां मते अस्माकं मते च वैलक्षण्यम्। अनया रीत्या व्यक्तिपक्षे लक्षणाघटक संबंध कल्पने गौरवमस्ति, जातिपक्षे तु लक्षणाघटक संबंध कल्पने लाघवमस्ति इति स एव पक्षः युक्तः इति अस्माकं मीमांसकानाम् अभिप्रायः। एतावता जातिः जातौ शक्तिः इति विषयः उपस्थापितः, तत्र प्रमाणञ्च प्रस्तुतम्। अधुना व्यक्तिशक्तिवादीनां मते, यतो हि ग्रन्थकारोऽपि एनमेव मतम् आश्रित्य समाधानं कृतवान्, तत्र सिद्धान्तत्वेन उपस्थापितवान्, तस्मात् व्यक्तिः नामार्थ इति पक्षस्य उपस्थापनम् अधुना क्रियते। पूर्वोक्तरीत्या जातिः नामार्थ इति साधयितुं युक्तिषु सतीष्वपि व्यक्तिरेव नामार्थः इति पक्षमपि आश्रयन्ते केचन, तदेव आश्रित्य ग्रन्थकारोऽपि व्यक्तिः नामार्थः इति समर्थयति। तत्र जातिपक्षाश्रयणे सन्ति काश्चन अनुपपत्तयः, तस्मादेव ग्रन्थकारेण तन्न इत्यारभ्य जातिपक्षः निराकृतः। जातिशक्तिपक्षस्य साधिकासु युक्तिषु
सतीष्वपि कथं व्यक्तिशक्तिवादं स्वीकरोति ग्रन्थकारः इति चेत् मूले तेन लिखितं गोत्वमस्ति इत्यर्थे अन्वयानुपपत्त्यभावेन गौरस्ति इति प्रयोगे व्यक्ति भान अनापत्तेः इति पंक्तिः तत्र वर्तते। अयं भावः तत्र गौरस्ति इति प्रयोगे जातिशक्तिवादिनां मते गोपदादुपस्थितस्य गोत्वस्यापि सत्तायाम् अन्वय संभवेन अन्वयानुपपत्तिरूपलक्षणाबीजस्य अभावात् तत्र लक्षणा न संभवति, तेन व्यक्तिबोधस्य अनुपपत्तिः। अत्र केचित् अन्वयानुपपत्तिः न लक्षणाबीजं तात्पर्यानुपपत्तिरेव लक्षणाबीजम्, अन्यथा गंगायां घोष इत्यत्र घोषपदस्य मीने लक्षणापत्तिः। तावतापि अन्वयानुपपत्तिपरिहारः संभवति इत्यतः दूषणोद्भावक मतमिदम् अयुक्तमिति चेत् न आयुर्वैघृतमिति वेदवाक्यानुरोधेन अन्वयानुपपत्तेरपि क्वचित् लक्षणाबीज स्वीकारात्, अन्यथा मीमांसकानां मते वेदस्य अपौरुषेयत्वेन कर्तृत्वाभावात् तात्पर्यस्य अभावे तात्पर्यानुपपत्तिरूपबीजाभावात् लक्षणायाः अभावात् लक्षणा एव न स्यात् तेषां मते। तर्हि अत्र जातिशक्तिवादिनः आक्षिपन्ति व्यक्तिशक्तिपक्षं स्वीकुर्वतां भवतां मतेपि व्यक्तीनामानन्त्यात् शक्त्यानन्त्यप्रसङ्गः तदवस्थ एव खलु, यतः प्रतिव्यक्ति शक्तिस्वीकारात् शक्तिग्रहसमये शक्तीनामपि आनन्त्यं भवत्येव। कथमयं दोषः परिहर्तव्यः इति क्लेशः भवतां पक्षे अस्त्येव इति चेत् अत्र व्यक्तिशक्तिवादिनः एवं समादधते अस्मन्मते व्यक्तीनाम् आनन्त्येपि अस्ति मार्गः तद्दोषपरिहाराय। तदित्थम् अस्माकं व्यक्तीनाम् आनन्त्येपि शक्यतावच्छेदक जातेः उपलक्षणत्वेन तदैक्येन च तादृश जात्युपलक्षित व्यक्तौ शक्तिस्वीकारेण अनंत शक्तिकल्पना विरहेण नास्ति गौरवम्। लक्ष्यतावच्छेदक तीरत्वादि शक्यतावच्छेदकस्य अवाच्यत्वे दोषाभावात्। अस्य अयं भावः जागरूकतया श्रोतव्यम्। व्यक्तौ शक्तिस्वीकारे व्यक्तीनाम् आनन्त्यात् अनेक शक्तिकल्पना प्रयुक्तं गौरवं स्यात् इति मुख्यं दूषणं खलु। तत्तु इत्थं परिह्रियते अस्माभिः व्यक्तीनाम् आनन्त्येपि न सर्वासु व्यक्तिषु प्रत्येकं शक्तिः कल्प्यते येन शक्त्यानन्त रूपदोषः स्यात्, अपितु एकैव शक्तिः कल्प्यते। व्यक्तीनाम् आनन्त्ये सति कथम् एकया शक्त्या निर्वाहः इत्युक्ते निर्वाहेपि कथं शक्त्यविषयस्य व्यक्त्यन्तरस्य बोधविषयत्वम् इति चेत् सर्वासु व्यक्तिषु विद्यमानम् अनुगत धर्ममादाय तेन धर्मेण व्यक्तीनाम् अनुगमं कृत्वा शक्तिः कल्प्यते। अर्थात् गवादि शब्दानां न गविशक्तिः अपितु गोत्वावच्छिन्ने गविशक्तिः, नाम जाति विशिष्ट व्यक्तौ शक्तिः अस्माभिः कल्प्यते। एका श्वेत गो व्यक्तिः गोत्वावच्छिन्ना इति तस्याः संग्रहे सिद्धे व्यक्त्यन्तरस्यापि गोत्वावच्छिन्नत्वात् तस्याः अपि संग्रहः सिद्ध्यति। एवञ्च एकस्यां व्यक्तौ शक्तिकल्पने शक्त्य विषयस्य व्यक्त्यन्तरस्य बोधविषयत्वानापत्तिरिति दूषणस्य नास्ति अवकाशः। सर्वस्याः अपि व्यक्तेः गोत्वावच्छिन्नत्वेन रूपेण शक्तिविषयत्वात् तेनैव रूपेण सर्वस्याः अपि व्यक्तेः शाब्दबोधविषयत्व संभवाच्च। एतदेव स्पष्टं भवति। इतोपि धर्मम् उपलक्षणीकृत्य शक्तिग्रहात् वस्तुतः तत्तद्धर्माकृति विशिष्टा व्यक्तिः बुध्यते, न तु तद्धर्म प्रकारेण इति व्यक्तिशक्तिवादः अस्माकम्। एतदेव जात्यादेः उपलक्षणत्वं यत् स्वाश्रयाणां व्यक्तीनां सर्वेषां स्वरूपतः शक्ति ग्रह विषयत्वं संपाद्य, एतदेव पुनः कथयामि, एतदेव जात्यादेः उपलक्षणं यत् स्वाश्रयाणां व्यक्तीनां सर्वेषां स्वरूपतः शक्तिग्रह विषयत्वं संपाद्य स्वयं शक्तिग्रहाविषयो बोधाविषयश्च। यथा काकवद्देव दत्तग्रहम् इत्यत्र काकः स्वोपलक्षित तृणत्वादिना
तद्ग्रहमितरेभ्यो व्यावर्तयति तथा जातिः व्यक्तिः उपस्थाप्य स्वोपलक्षिताभिः व्यक्तिभिः शक्तिमितरेभ्यो व्यावर्तयति। एवञ्च शक्यव्यक्तीनाम् आनन्त्येपि उपलक्षणीभूत घटत्वादिजातेः ऐक्यात् शक्तेरेक्यं कारणतायाः निरूपक आश्रयव्यक्ति बाहुल्येपि अवच्छेदक दण्डत्वादेः ऐक्यात्। अत्र शक्यः घटः शक्यतावच्छेदकं घटत्वं तद्धि सर्वत्रापि शक्येषु अनुगततया एकमेव इति अभिप्रायः। तेन शक्यतावच्छेदक भेदे एव शक्तेः भेदः इति फलितम्, अतः नास्ति अनंत शक्ति कल्पना रूप गौरवम् इति। पुनः अत्र शंका क्रियते, अनया रीत्या निरूपिते गोत्वादेः जातेः शक्यतावच्छेदकत्वे शक्यत्वे सति शक्य विशेषणस्यैव शक्यतावच्छेदकत्व नियमेन गोत्वादिकमपि शक्यं स्यात् तर्हि कथमुच्यते शक्यं गौरित्येव। अत्र समाधानं प्रकृतशंकां मनसि निधाय ग्रंथकारेण मूले एव उक्तम्। अत्र समाधानं प्रकृतशंकां मनसि निधाय ग्रंथकारेण मूले एव उक्तं। लक्ष्यतावच्छेदक तीरत्वादि शक्यतावच्छेदकस्य तीरत्वादिवत् शक्यतावच्छेदकस्य अवाच्यत्वे दोषाभावात्। अयं भावः अस्य गंगायां घोषः इत्यत्र शक्य संबंधो लक्षणा इति पक्षे तटत्व तटयोः एकविध शक्य रूप संबंधः लक्षणा न संभवति। तटत्वस्य अलक्ष्यत्वेपि तस्य लक्ष्यतावच्छेदकत्वम् अंगीक्रियते। एवमेव घटं प्रति दण्डत्वस्य अन्यथा सिद्धत्वेन कारणत्वाभावेपि कारणतावच्छेदकत्वम् अंगीक्रियते। तथैव प्रकृतेपि गोत्वादिजातेः अशक्यत्वेपि शक्यतावच्छेदकत्वे न किमपि बाधकम्। एवञ्च तस्य शक्तिग्रह विषयत्वं नावश्यकम्। तस्मात् भवदुक्तरीत्या शक्य विशेषणस्य शक्यतावच्छेदकत्व नियमेन गोत्वादिकमपि शक्यं स्यात् इत्युक्ते कोऽपि क्लेशः नास्ति। पुनः पूर्वपक्षी जातिशक्तिवादी व्यक्तिशक्तिवादिनं प्रति एवम् आक्षेपं करोति, नागृहीत विशेषणा बुद्धिर्विशेष्ये उपजायते इति पूर्वोक्त न्यायेन विशिष्ट ज्ञाने विशेषण ज्ञानं कारणं भवति। एवञ्च उपजीव्यत्वात् गोत्वादिजातेरेव वाच्यत्वम् उचितम्। कथम् उच्यते व्यक्तेः वाच्यत्वम् इत्युक्ते अत्र सिद्धान्ती कथयति व्यक्तिशक्तिवादी, नागृहीत विशेषणा बुद्धिर्विशेष्ये उपजायते इति न्यायस्य विशेषण विशिष्ट विशेष्य बोधे तात्पर्येपि त्वदुक्त तात्पर्ये मानाभावात्। किमुक्तं भवता जातिशक्तिवादिना, जातेः उपलक्षकत्वेन तदाश्रय सकल व्यक्तिबोधेन व्यक्त्यंतर बोधा प्रसंगभंगः भवति, सोऽपि भंगः नास्ति इति। इतोपि स्पष्टं कथयामि कोऽस्य कथनस्य अभिप्रायः इत्युक्ते, यदनेन न्यायेन इदमेव खलु प्रतीयते यद् विशिष्टज्ञाने विशेषणज्ञानं कारणं भवति। विशिष्टज्ञाने विशेषणज्ञानम् आवश्यकं, न तु विशेषणे शक्तिः विशेष्ये लक्षणा इति भवद्भिः मीमांसकैः यत् कल्पितं तत्तु कथमपि अस्मादर्थः नायाति। किञ्च अस्मन्मद निराकरणाय यच्चोक्तं भवद्भिः एकस्यां व्यक्तौ शक्त्युपदेशे व्यक्त्यन्तरे तदभानेन तद्बोधा प्रसंगादिति तदपि न। अत्र पक्षे कस्याञ्चित् एकस्यामेव व्यक्तौ न शक्तिः स्वीक्रियते, अपितु जात्युपलक्षितासु सर्वास्वपि व्यक्तिषु एकैव शक्तिः कल्प्यते इति सर्वासां बोधे न किंचित् बाधकं। तदुक्तं कुमारिलभट्टपादैः तंत्रवार्तिके, आनन्त्येपि हि भावानाम् एकं कृत्वोपलक्षणं शब्दः सुकर संबंधो न च व्यभिचरिष्यति इति। तत्र भावानाम् इत्युक्ते वाच्यत्वेन अभिमतानां, कारिकायाः अर्थः उच्यते भावानां वाच्यत्वेन अभिमतानां घटादि व्यक्तीनां आनन्त्येपि नानात्व परिच्छेद्यत्वेपि एकं नाम अनुगत जाति धर्मम् उपलक्षणं शक्य व्यावर्तकम् इति कृत्वा तदंगीकृत्य शब्दः गवाद्यात्मकः
सुकर संबंधः सुग्राह्य गवादिनिष्ठ वाच्यता संबंधः यह सुकर संबंधः न च व्यभिचरिष्यति शक्तिग्रहा विषय व्यक्तिं न बोधयिष्यति इति कारिकार्थः। एवञ्च व्यक्तीनाम् आनन्त्येपि एकमनुगत धर्ममादाय तदवच्छिन्ने शक्तिकल्पनेन न दोषः इति तु भाट्टपादानां कारिकायाः संगृहीतार्थः। अत्र इदं युक्त्यन्तरं प्रस्तूयते। अत्र पक्षे व्यवहारः एव मुख्ययुक्तित्वेन प्रदर्शयितुं शक्यते। व्यवहारः शक्तिग्राहक शिरोमणिः इति भवद्भिरपि स्वीक्रियते, सर्वैः स्वीक्रियते। तदुक्तं वृद्धैः प्राचीनैः शक्तिग्रहं व्याकरणोपमान कोशाप्तवाक्यात् व्यवहारतश्च वाक्यस्य शेषाद्विवृतेर्वदन्ति सान्निध्यत सिद्धपदस्य वृद्धाः इति। एवञ्च शक्तिग्राहक शिरोमणिस्तु व्यक्तावेव शक्तिं साधयति ग्राहयति। गामानय अश्वं बधान इत्यादि वृद्ध व्यवहारात् शक्तिं गृह्णन् बालः व्यक्तावेव शक्तिं गृह्णाति न तु जातौ। अनुभव सिद्धश्च अयं विषयः। अतः बालेन वृद्ध व्यवहारात् व्यक्तावेव शक्तिगृहात् तस्यामेव शक्तिकल्पनम् उचितम्। एतावता व्यक्तिशक्तिवादः उपस्थापितः। तत्र व्यक्तिः नामार्थः इत्यत्र शास्त्रीयमपि प्रमाणमस्ति। न केवलं तत्र अस्माभिः एताः युक्तयः उक्ताः ताः एव प्रमाणं भवन्ति, अपि तु शास्त्रीयं प्रमाणमपि अधुना उच्यते। तद् शास्त्रसम्मतिश्च अत्र पक्षे वर्तते। सूत्रकाराणां पाणिनिमहर्षीणामपि सम्मतिः अत्र वर्तते। तद्यथा भगवता पाणिनिना अणुदित्सवर्णस्य च प्रत्यय इति सूत्रं स्वरूपाणाम् एकशेषे एकविभक्तौ इति सूत्रं च प्रणीतं। तत्सूत्रद्वयेन पाणिनेः व्यक्तिशक्तिवादे एव अभिप्रायो अस्ति इति अनुमीयते। तथा हि इको यणचि अस्य च्वौ इत्यादिषु अकार इकारादयः स्वसवर्णान् 18 वर्णान् गृह्णीयुरिति धिया पाणिनिना अणुदित्सवर्णस्य च प्रत्ययः इति सूत्रं प्रणीतम्। यदि पाणिनेः जातिशक्तिवादो अभिप्रेतः स्यात् तर्हि इदं सूत्रमेव नारब्धं स्यात्। तथा हि जातिशक्तिवादे ब्राह्मणो न हन्तव्य इत्युक्ते जातेश्च हनन निषेधायोगात् जात्यवच्छिन्नो न हन्तव्य इत्यर्थे पर्यवसानं कृत्वा ब्राह्मणत्वा विशेषेण सर्वेपि ब्राह्मणाः न हन्तव्या इत्यर्थः सिद्ध्यति। तथा अकारादिशब्देनापि अत्वादिजातयः उच्यन्ते। जातिषु उच्यमानं कार्यम् अनुपपन्नं सत् लक्षणया आक्षेपेण वा सर्वेपि अकाराः गृह्यन्ते एव इति अणुदिसूत्रारम्भः एव तत्र व्यर्थः स्यात्। तद्रीत्या यदि व्यक्तिशक्तिवाद पक्षः स्वीक्रियते तदा एकेन अकारेण एकैव अकार व्यक्तिः ग्राह्या इति 18 अकाराणां ग्रहणसिद्ध्यर्थम् अणुदिसूत्रारम्भस्य सार्थक्यं भवति। एवञ्च अनेन सूत्रेण एतत् सूत्र आरम्भेण इदं ज्ञायते यत् पाणिनिः व्यक्तिशक्तिवादपक्षमेव समर्थयते इति। तुल्यया रीत्या स्वरूपसूत्रमपि अत्रार्थे ज्ञापकम्। जातिपक्षे तज्जात्यनुगतीकृत अनेक व्यक्तीनाम् एकेनापि शब्देन अभिधान संभवात् एकशेषसूत्रं नारम्भणीयम्। केवल व्यक्तिशक्ति पक्षे तु एकेन शब्देन एकस्याः एव व्यक्तेः अभिधानात् द्व्यादिव्यक्तिबोधार्थं द्व्यादिशब्दोपादानस्य आवश्यकत्वेन तत्र इतरनिवृत्तिपूर्वक एकस्यैव अवस्थानार्थं तदारम्भणीयम्। एकशेषसूत्रारम्भेण च पाणिनिमहर्षिणा केवल व्यक्तिपक्षो मनसि धृतः इति अवगम्यते। तथा च केवल व्यक्तिशक्तिवादपक्षे स्वरूपसूत्रम् अणुदितसूत्रं च प्रमाणम्। एवञ्च केवल व्यक्तिरेव नामार्थः इति व्यक्तिशक्तिवादिनां मतं। तदैव अत्र सिद्धान्तरूपेण ग्रन्थकारेणापि उपस्थापितम्। अधुना एतावता महता प्रबन्धेन अस्माभिः पंचकं प्रातिपदिकार्थः इत्यत्र जातिः नामार्थो वा व्यक्तिः नामार्थो वा इति मतमतान्तरनिरूपणपुरस्सरं विचारितं। तत्र आदौ पूर्वस्य अस्य च प्रकरणस्य का संगतिः इत्यपि प्रदर्शितं। तत्तु कारकार्थं नाम विभक्तीनामर्थमुक्त्वा तत्प्रकृतिभूतस्य नाम्नः को वा अर्थः इति कृत्वा कारकप्रकरणानन्तरं नामार्थप्रकरणस्य आरम्भः इति।
ततः नाम्नि उच्चारिते तत्र स्वार्थ द्रव्य लिंग संख्या कारकाणां क्रमिकोपस्थित्या एतत् पंचकं मिलित्वैव पंचकं प्रातिपदिकार्थः इति सिद्धान्तश्च वर्तते इति निरूपितं। तत्र पंचसु अर्थेषु स्वार्थरूप प्रवृत्ति निमित्तम् एकमेव नामार्थः इति प्रथमः पक्षः, प्रवृत्ति निमित्तं नार्थः अपि तु द्रव्यं नामार्थः भवति इति द्वितीयः पक्षः, न केवलं प्रवृत्ति निमित्त द्रव्ये अपि तु स्वार्थ द्रव्य लिंगानि त्रयमपि नामार्थः इति तृतीयः पक्षः। एवमेव एतत् त्रितय सहित वचनं नाम संख्यापि नामार्थः इति चतुर्थः पक्षः। एतत् चतुष्टययुतकारकं पंचकं प्रातिपदिकार्थः इति पंचमः पक्षः इति पंचानामपि संक्षेपेण प्रस्तावः कृतः। तत्र विस्तरेण तु अस्मिन् पाठे जातिः नामार्थः उत व्यक्तिरिति पठितं। जातिशक्तिवादिनो हि मीमांसकाः व्यक्त्यानन्त्यात् शक्त्यानन्त्यापत्तिदोषसत्वात् लाघवात् प्रतिव्यक्ति अनुगतायां जातावेव शक्तिकल्पनम् उचितम् इति प्रत्यपीपदन् तत्र तत्पक्षसाधकयुक्तयश्च प्रदर्शिताः। तैः यथा नागृहीत विशेषणा बुद्धि विशेष्येषु उपजायते विशेष्यं नाभिधागच्छेत् क्षीणशक्तिर्विशेषणे इत्याभ्यां न्यायाभ्याम् अन्याभिश्च युक्तिभिः जातौ शक्तिः साधिता। व्यक्तिशक्तिवादी मते स्थित्वा ग्रंथकारेण तस्याः युक्तेः खण्डनं च सयुक्तिकं कृतं। तेन अन्ते व्यक्तावेव शक्तिकल्पनम् उचितम् इति आयातम्। अतः परं ये त्रयः पक्षाः अवशिष्टाः नामार्थविषये तथैव एतदितर षष्ठोऽपि पक्षः कश्चन सूचितः आसीत् आरम्भे शब्दोऽपि शाब्दबोधे भासते इति एतत् पंचक सहित शब्दः प्रातिपदिकार्थः इत्यपि पक्षः वर्तते। तस्यापि समर्थनं करिष्यते। तत्सर्वम् अग्रिमपाठे विचार्यते। अनेन समाप्तोऽयं पाठः। शुभमस्तु।